అందరికి ఓం శ్రీ గణేశాయ నమః. శ్రీ సరస్వత్యై నమః. శ్రీపాదవల్లభ నరసింహ సరస్వతి శ్రీ గురుదత్తాత్రేయాయ నమః. దత్తాత్రేయ సమారంభాం నృసింహాదిక మధ్యమాం సచ్చిదానంద పర్యంతం వందే గురు పరంపరాం. గణపతి గురుమేకం సచ్చిదానంద రూపం విబుధ నివహ సేవం యోగమార్గాదిరూఢం శరణముపగతానాం ఆర్తిసంఖ్యాత్రివజ్రం మమ హృదయ నివాసం భక్తినమ్రో నమామి. శ్రీ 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 గణపతి సచ్చిదానంద సద్గురుభ్యో నమః. జై గురుదత్త. రమ్య గారు జై గురుదత్త మేడం. 28 కర్మయోగం. అవునండి. థర్డ్ చాప్టర్ కర్మయోగ. టుడే 28 నుంచి చెప్పుకుంటున్నాం. తత్వవిత్తు మహాబాహో తత్వవిత్తు మహాబాహో తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయోః విభాగయోః గుణకర్మ విభాగయోః గుణాగుణేషు వర్తంతే గుణాగుణేషు వర్తంతే గుణాగుణేషు వర్తంతే ఇతి మత్వా న సజ్జతే ఇతి మత్వా న సజ్జతే ఇతి మత్వా న సజ్జతే తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయోః తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయోః తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయోః గుణాగుణేషు వర్తంతే ఇతి మత్వా న సజ్జతే గుణాగుణేషు వర్ధంతే ఇతి మత్వా న సజ్జతే గుణాగుణేషు వర్తంతే ఇతి మత్వా న సజ్జతే తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయోః గుణాగుణే చెప్పండి. చదవండి మేడం మొత్తం. గుణాగుణేషు వర్తంతే ఇతి మత్వా న సజ్జతే తత్వమిత్తత్మవిత్తు మహాబాహో గుణకర్మ విభాగయోః గుణాగుణేషు వర్తంతే ఇతి మత్వా న సజ్జతే తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయోః గుణాగుణేషు వర్తంతే ఇతి మత్వా న సజ్జతే. ప్రకృతేర్గుణసమ్మూఢాః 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 దాకి కూడా గుర్తుంది. సమ్మూఢాః ప్రకృతేర్గుణసమ్మూఢాః సజ్జంతే గుణకర్మసు సజ్జంతే గుణకర్మసు సజ్జంతే గుణకర్మసు తాన కృత్స్నవిదో మందాన్ తాన కృత్స్నవిదో మందాన్ తాన కృత్స్నవిదో మందాన్ కృత్స్నవిన్న విచాలయేత్ కృత్స్నవిన్న విచాలయేత్. జై గురుదత్త. మళ్ళా చెప్పరా, వినిపించలేదు. వినిపించలేదండి, ఒక నిమిషం. కృత్స్నవిన్న విచాలయేత్. మళ్ళా చెప్పండి.
कृत्स्नविन्न विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि मयि सर्वाणि कर्माणि मयि सर्वाणि कर्माणि मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा सन्न्यद्या सन्न्यस्याध्यात्मचेतसा सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा निराशीर्निर्ममो भूत्वा निराशीर्निर्ममो निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः युध्यस्व विगतज्वरः युध्यस्व युध्यस्व विगतज्वरः मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः निराशीर्निर्ममो भूत्वा यद्यस्व विगतज्वरः निराशीर्निर्ममो भूत्वा यद्यस्व विगतज्वरः युध्यस्व यु कदति युध्यस्व विगतज्वरः मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् ये मे मतमिदं नित्यम् ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः अनुतिष्ठन्ति मानवाः अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः
श्रद्धावन्तो न शूयन्तः श्रद्धावन्तो न शूयन्तः न सूयन्तः न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः मुच्यन्ते तेऽपि कर्मभिः मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः श्रद्धावन्तो न शूयन्तः मुच्यन्ते तेऽपि कर्मभिः श्रद्धावन्तो न शूयन्तः मुच्यन्ते तेऽपि कर्मभिः నసు లాగా వినిపిస్తుంది రమ్య గారు వాయిస్. ఆ నస్సు అని చదువుతున్నాను మేడం నేను. ఓకే ఓకే. అంటే నాకేమన్నా అలా ప్రాబ్లం ఉందేమో అలా వినిపిస్తుంది. ఓకే ఇప్పుడు చెప్తానండి. ఏ మే మతమిదం నిత్యం అనుతిష్ఠन्ति మానవాః శ్రద్ధావంతో న సూయంతః ముచ్యంతే తేపి కర్మభిః ఏమే మతమిదం నిత్యం అనుతిష్ఠन्ति మానవాః శ్రద్ధావంతో న సూయంతః ముచ్యంతే తేపి కర్మభిః ఏమే మతమిదం నిత్యం అనుతిష్ఠन्ति మానవాః శ్రద్ధావంతో న సూయంతః ముచ్యంతే తేపి కర్మభిః ये त्वेतदभ्यसूयन्तः ये त्वे तदभ्यसूयन्तः ये त्वे तदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् ये त्वे तदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् ये त्वे तदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वे तदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वे तदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः
सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि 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 प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति निग्रह किं न करिष्यति निग्रह किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे इन्द्रियस्येन्द्रियास्यार्धे इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् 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 तौ ह्यस्य परिपन्थिनौ तौ ह्यस्य परिपन्थिनौ तौ ह्यस्य परिपन्थिनौ तौ ह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ Thank you, Ramya garu. ఓకే మేడం జై గురుదత్త Jai.